ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ आगन्तामारिषण्यतप्रस्था मापस्थाता समन्यवः स्थिराचिन्नमयिष्णवः वेलुपविभिर्मरुतरुभुक्षण आरुद्रासः सुदेतिभिः ईशानो अद्यागता पुरस्पृहो यज्ञमासो ओभरीयवाः विद्माहि रुद्रियाणां शुष्ममुग्रं मरुतां शिमेवतां विष्णोरेशस्य मेढुषाम् विद्वीपानि पापतन्तिष्ठद्दुच्छुनोभे युजन्तरोदसी प्रधन्वा अन्यैरतशुभ्रखादयो यदेजतः स्वभानवः अच्युताचिद्वो अज्मन्नानानदति पर्वतासो वनस्पतेः भूमिर्यामेषु रेजते अमा आयवो मरुतो जातवेद्यौर्जिः एत उत्तरा बृहत् यत्र नरो देदिशते तनूष्वात्वक्षांसि बाह्वो ओजसः स्वधामनुश्रियन्नरो महित्वेषा अमवन्तो वृषप्सवः वहन्ते अहृतप्सवः गोभिर्वाणो अज्यते सोभरीणां रथे कोशे हिरण्यये गोबन्धवः सुजाता स इषे भुजे महान्तो नस्परसेनो प्रतिवो वृषदञ्जयो वृष्णे श्रद्धा आयमारुताय भरद्वम् हव्यावृषप्रयावणे वृषणश्वेन मरुतो वृषप्सुना रथे रुशनाभिना आश्येनासो न पक्षिणो वृथा नरो हव्यानो वीतये गता समानमन्ये एषां विभ्राजन्ते रुक्मासो अधिबाहुषु दविद्युततृष्टयाः त उग्रासो वृषण उग्रवाहवो न किष्टनोषु एतिरे स्थिरा धन्वान्यायुधारथे एषु वो नीकेष्वधिश्रियाः एषामर्णो न सप्रथो नाम त्वेषं शश्वतामेकमिद्भुजे वयो न पित्र्यं सहाः तान्वन्दस्व मरुतस्तान् उपस्तुहि तेषां हि धुनीनाम् अराणान्न च रमस्तदे एषां दानामह्ना तदे एषां सुभगः स व ऊतिश्वासपूर्वा आसु मरुतो व्युष्टिषु यो वा नूनमुतासते यस्य वा यूयं प्रतिवाजिनो नर आहव्या वीतये गथा अभिषद्युम्नैरुतवाजसातिभिः सुम्नावो ओधूतयो नशत यथा आरुद्रस्य सूनवो दिवो वशन्त्यसुरस्य वेधसाः युवा नस्तथेदसत ये चार्हन्ति मरुतः सुदानवस्मन्मीळुषश्चरन्ति ये अतश्चिदा न उपवस्य सा हृदा युवा न आववृध्वं यो न ऊषु न विष्ठया वृष्णः पावकान् अभिसोभरे गिरा गायगा इव चर्कृषत साहाये सन्ति मुष्टिः बहव्यो विश्वा आसु पृत्सुहोतृषु वृष्णश्चन्द्रान्न सुश्रवस्तमान् गिरा वन्दस्व मरुतो अह गावश्चिद्घासमन्यवः स जात्ये एन मरुतः स बन्धवः रिहते ककुभो ओमितः मर्तश्चिद्वो नृतवो रुक्मवक्षस उपभ्रातृत्वमायते अधिनो गातमरुतः सदा हि व आपित्वमस्ति निध्रुवे मरुतो मारुतस्य न आभे एषजस्य वहता सुदानवः यूयं सखायः सप्तयः याभिः सिन्धुमवत याभिस्तूर्वथ याभिर्दशस्यथा क्रिविम् मयो नो भूतोतिभिर्मयो भुवः शिवाभिरसचद्विषः यत्सिन्धौ यदसिज्ञां यत्समुद्रेषु मरुतः सुबर्हिषः यत्पर्वतेषु भेषजं विश्वं पश्यन्तो बिभृथा तनूष्वातेना नो अधिवोचत क्षमारपो मरुत आतुरस्य न इषर्ता विहृतं पुनः। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ।